तेजो मयि देहि ॐ वीर्यमसि वीर्यं मयि देहि ॐ बलमसि बलं मयि देहि ॐ ओजस्रोजो मयि देहि ॐ मन्युरसि मन्युं मयि देहि ॐ सहोसि सहो मयि देहि ॐ तनुवाग्नेसि तन्वं मे पाहि ॐ आयुर्वाग्नेसि आयुर्मे देहि ॐ वर्चोराग्नेसि वर्चो मे देहि ॐ अग्नेयन्ने तन्वा ऊनं तन्महाप्रणः सर्वे भवन्तो सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं शोभरहितः सज्जनाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण मयि महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु ॐ ब्रह्मन् ब्रह्मणो ब्रह्मवर्चसि जायताम् आराष्ट्रे राजन्यशूरैषव्यो अतिर्व्याधिमहारथो जायताम् रौद्रे धेनुर्वोढानड्वानाशो शक्तिः पुरन्धिर्योषाधिष्णोरथेष्टाः सभेयो युवासे जमानस्य धीरो जायताम् निकामे निकामेन पर्जन्यो वर्षतो फलवर्चो नमोषधया पश्यन्ता योगक्षेमो